ओम यां मेधां देवगणाः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्य सदस्याः संस्कृतस्य कृते दत्तप्राणाः भारतवर्षस्य वरिष्ठाः विद्वांसः व्यासश्री ज्ञानगंगायाः यात्रायां बद्धादराः मान्याः। अद्य अस्माकं 63तमं व्याख्यानं भविष्यति, यत्र भारतवर्षस्य वरिष्ठाः विद्वांसः अस्माकं सर्वेषां गुरवः उत्कले विशेषतया उत्कले संस्कृतस्य प्रचाराय प्रसाराय व्याकरण शुद्धिकरणाय अर्थात वाक्य संस्काराय ये द्रोणतुल्याः आचार्याः सन्ति ते अद्य अस्माकं तो आमन्त्रणं स्वीकृत्य अस्माभिः संयुक्ताः सन्ति। आचार्याः कालीप्रसन्न शतपथी महोदयाः वयं सर्वे जानीमः। आचार्याः बहुषु क्षेत्रेषु संस्कृत भारती मध्ये कार्यं कुर्वन्ति। अमृत भाषा इत्यस्य प्रचारे प्रसारे कार्यं कुर्वन्ति। लोकभाषा प्रचार समिति लोकसुश्री इत्यस्यापि सम्पादने कार्यं कृतवन्तः। इदानीम् उत्कल संस्कृत विद्वत् परिषदः अध्यक्षत्वेन अपि कार्यं कुर्वन्ति। यद्वास्तु नाम स्नेहमय पुरुषस्य मूर्तिमान् पुरुषः मूर्तिमान् पुरुषः भवन्ति आचार्याः। तथैव ते अस्माकं निमन्त्रणं स्वीकृत्य अद्य अस्माभिः संयुक्ताः सन्ति। अस्माकं व्यासश्री ज्ञानदीप व्याख्यानमालायाः महामान्याः सभापतयः आचार्य हरिकृष्ण शतपथी महोदयाः, आचार्य प्रमोद चंद्र मिश्र महोदय, प्रशांत कुमार महला महोदयाः। विलम्बो जातः, तथापि अहं क्षमां याचे तदर्थमेव। इदानीं कार्यक्रमम् अग्रे झटित्येव सारयामः। अहम् अनुरुन्धे दुर्गाशरणरथ महोदयाः एव वैदिकमङ्गलम् उपस्थाप्य अस्माकं विघ्नं दूरीकुर्वन्तु। तथा प्रशांत कुमार महला महोदय कार्यक्रमम् अग्रे सारयिष्यन्ति। दुर्गाशरण कार्यक्रम दुर्गा माना दुर्गा नहीं होना है जॉइन करिथिले अस्तु तरी अग्रे प्रशांत कुमार महला बुद्धेश्वर तुम्हें गोटे वैदिक मंगलाचरण कर दिया सर। ओम विश्वानि देव सवितर दुरितानि पराशुभ यद्भद्रं तन्न आसुव। ओम अग्नेन यस्सुपथा राये अस्मन् विश्वानि देव वयुनानि विद्वान् यो योऽद्यस्मत् जुहुराणमेन भूयिष्ठां ते नम उक्तिं विदेम। ओम शांति शांति शांति। ओम अस्तु। प्रशांत कुमार महला महोदय संप्रार्थ्यन्ते। इदानीं कार्यक्रमम् अग्रे सारयन्तु। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अयिमान्यः महर्षि वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः
अस्माकं समेषां गुरवः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः बहूनां विश्वविद्यालयानां कुलपतिचराः आचार्याः हरेकृष्ण सत्पथि महोदयाः भवन्तः सर्वे जानन्ति येषाम् आशीर्वादेन येषाम् अनुप्रेरणया अयं कार्यक्रमः प्रचलति ते भवन् अस्माकं समेषां कृते कार्यक्रमस्य प्रारम्भे आशीर्वादं प्रयच्छन्ति अपि च अस्य कार्यक्रमस्य उद्देश्यं प्रतिपादयन्ति इति हेतोः महोदयानां कार्यक्रमस्य प्रारम्भे अहं स्वागतं करोमि तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अपरे ये भवन्ति अस्माकम् आचार्याः ते भवन्ति कविकोकिलाः विद्वत्तल्लजाः नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः आचार्याः प्रमोदचन्द्र मिश्र महोदयाः ये अत्र उपस्थितानां समेषाम् आनुष्ठानिकरूपेण स्वागतं कुर्वन्ति ते अपि अस्माकं समेषां गुरवः कार्यक्रमस्य प्रारम्भे तेषामपि अत्र अहं स्वागतं करोमि तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः वस्तुतः ते भवन्ति छात्रवत्सलाः छात्राणां कृते दत्तप्राणाः छात्राणाम् उपकारार्थं सदैव ते यतमानाः सन्ति नूतनं विषयम् आनीय अत्र प्रतिरविवासरं यथासमयम् उपस्थापयन्ति इति हेतोः तेषामपि अत्र अहं स्वागतं करोमि। महदिदं सौभाग्यम् अद्य अस्माकम् आमन्त्रणं स्वीकृत्य आधारपुरुषरूपेण अस्माभिः सह ये संयोजिताः सन्ति तेषां विषये भवन्तः सर्वे श्रुतवन्तः ते भवन्ति आचार्याः कालीप्रसन्न सत्पथि महोदयाः उत्कले अवस्थितस्य उत्कल संस्कृत विद्वत् परिषदः इमे भवन्ति सभापतयः संस्कृतस्य कृते ते भवन्ति दत्तप्राणाः संस्कृतस्य कथं प्रचारः प्रसारः भवेत् तदर्थं सदैव ते कार्यं कुर्वन्ति यतमानाः सन्ति इति हेतोः व्यासश्री परिवार पक्षतः तेषाम् अत्र अहं स्वागतं करोमि तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अत्र मन्ये अद्य अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः न सन्ति इति हेतोः इदानीम् अहम् अनुरुन्धे अस्माकं सभापतयः आचार्याः हरेकृष्ण सत्पथि महोदयाः ते अस्माकं समेषां कृते आशीर्वचन पुरस्सरम् अस्य कार्यक्रमस्य अस्य विषयस्य महत्त्वम् उपस्थापयन्तु इति आचार्याः। धन्यवादाः प्रशांत कुमार महला महोदयाः धन्यवादाः बुद्धेश्वर षडङ्गी महोदयाः अस्माकं सर्वेषाम् अद्य अभिनन्दनीयाः आधारपुरुषाः डॉक्टर कालीप्रसन्न सत्पथि महोदयाः उपस्थिताः सर्वे व्यासश्री परिवारस्य मान्याः सदस्याः कनिष्ठाः वरिष्ठाः विद्वांसः अद्य अस्माकम् आलोचनाचक्रे भारतीय ज्ञान परंपराम् आधारीकृत्य उपनिषदाम् उपरि एकं व्याख्यानं भविष्यति तद् व्याख्यानं प्रदास्यन्ति कालीप्रसन्न सत्पथि महोदयाः येषां प्रसंगे इतः पूर्वं बुद्धेश्वर षडङ्गी महोदयैः तथा प्रशांत कुमार महला महोदयैः विस्तृततया आलोकपातः कृतः। कालीप्रसन्न सत्पथि महोदयाः अस्माकम् उत्कल प्रदेशस्य अपि तु कदाचित् भारतवर्षस्य अपि सुपरिचिताः विद्वांसः ते भारतीय ज्ञान विज्ञान परंपरायाः एव मूर्तिमन्तः अवतार स्वरूपाः भवन्ति। अद्य जं विषयम् आधारीकृत्य ते स्वकीयं व्याख्यानम् उपस्थापयन्ति तस्मिन् विषये तेषां महान् प्रवेशः विद्यते। ते शास्त्रज्ञः विद्वांसः बहुकालं यावत् ते अध्यापनं कृतवन्तः। बहुषु अनुष्ठानेषु विशेषतः कटक मंडलस्य बोर्ड ऑफ सेकेंडरी एजुकेशन उच्च इंग्राजी विद्यालय मध्ये अध्यापनं कृत्वा
ते महतीं ख्यातिमेव अर्जितवन्तः। भारतीय ज्ञान परंपरायाः आलोचनम् अद्य साम्प्रतिकयुगे सर्वत्र एव भवति। विशेषतः अस्माकं NEP 2020 इति कार्यक्रमस्य क्रियान्वयनानन्तरं प्रचलनानन्तरं तथा प्रवर्तनानन्तरं सर्वत्र एव IKS इति चर्चा भवति। किन्तु IKS चर्चा कदाचित् संपूर्णा नैव भविष्यति यावत् पर्यन्तं वयं संस्कृतशास्त्रस्य गभीरतमम् अध्ययनं न कुर्मः। अतः भारतीय ज्ञान परंपराम् आधारीकृत्य अयमेव अस्माभिः कार्यक्रमः सञ्चाल्यते, यत्र प्रायशः सर्वे संस्कृतज्ञाः एव सम्मिलिताः भवन्ति। अन्य संस्कृतप्राणाः संस्कृतप्रेमिणः अपि विद्यन्ते। ते अपि ज्ञातुं शक्नुवन्ति यत् समग्र संस्कृतवाङ्मये कथं भारतीय ज्ञान परंपरा सन्निहिता विद्यते। वेदातारभ्य अद्यतन कार्यं वा शास्त्रं यावत् अवश्यं भारतवर्षस्य प्राचीनकाले जानि शास्त्राणि विरचितानि सन्ति। येषु शास्त्रेषु अस्माकं ज्ञानस्य विषयः विद्यते, विज्ञानस्य विषयः विद्यते, प्रयुक्तिविद्यायाः विषयः अस्ति, साहित्यस्य विषयः अस्ति, कलायाः विषयः अस्ति, दर्शनस्य विषयः अस्ति, आयुर्वेदस्य विषयः अस्ति, ज्योतिषशास्त्रस्य विषयः अस्ति, शिक्षाशास्त्रस्य विषयः अस्ति। अहं तु चिन्तयामि ब्रह्मविद्यायाः आलोचनं कृतम्। अहं चिन्तयामि तानि सर्वाणि शास्त्राणि वेदातारभ्य उपनिषद यावत् रामायणं महाभारतं काव्य विविधानि काव्यानि आयुर्वेदं धनुर्वेदं गान्धर्ववेदं यावत् धर्मशास्त्रं यावत् अर्थशास्त्रं यावत् तावन्ति सर्वाणि एव शास्त्राणि संस्कृतभाषायामेव विरचितानि। अतः भारतीय ज्ञान परंपरायाः उपयुक्तरूपेण यदि वयं विश्लेषणं कर्तुम् इच्छामः तर्हि संस्कृतभाषायाः प्रवर्तनं, संस्कृतभाषायाः अध्ययनम् अध्यापनं सर्वत्र एव कर्तव्यम्। किन्तु दुष्यते जनाः एकस्मिन् वर्षे कथयन्ति भारतीय ज्ञान परंपरायाः विकासः अस्तु, अन्यस्मिन् पार्श्वे कथयन्ति अस्माकं पाठ्यक्रमेषु वा अस्माकम् अनुष्ठानेषु वा अस्माकम् अनौपचारिकतया अपि संस्कृतभाषायाः चर्चा मास्तु इति केचन एव जे भारतीय ज्ञान परंपरायाः विद्वेषिणः भवन्ति। भारतीय ज्ञान परंपरायाः प्रकृतम् अर्थं ये न जानन्ति, भारतीय परंपरायाः जे अवमूल्यायनं कुर्वन्ति, जे भारतीय परंपरां विहाय पाश्चात्य परंपरा द्वारा प्रकारान्तरेण अनुप्राणिताः भवन्ति, ते एवं कथयन्ति संस्कृत भाषा तु कदापि क्षीणा नैव भविष्यति, विलुप्ता नैव भविष्यति। यावत् गंगा च गोदा च यावत् विंध्य हिमाचलो तावदेव हि यावत् भारतवर्षं स्यात् तावदेव हि संस्कृतं। भारतवर्षत्वं तावत् कालपर्यन्तं स्थास्यति यावत् पर्यन्तं संस्कृतम् अस्ति। अतः अद्य मम कथनस्य अयम् अभिप्रायः, अद्य जे ज्ञान परंपराम् आधारीकृत्य उपनिषदां वैशिष्ट्यम् आधारीकृत्य महत्त्वम् आधारीकृत्य ब्रह्म विद्यायाः महत्त्वम् आधारीकृत्य जे व्याख्यानं प्रदास्यन्ति ते संस्कृते धुरीणाः विद्वांसः सन्ति। अतः व्यासश्री परिवार पक्षतः तेभ्यः महोदयेभ्यः पुनरेकवारं सर्वेषां पक्षतः स्वागतं सुस्वागतम् अभिनन्दनं शुभाभिनन्दनं करोमि। ये च अत्र उपस्थिताः अस्माकं सदस्याः वरिष्ठाः सदस्याः तेभ्यः अपि नमो नमः। जे कनिष्ठाः सदस्याः सन्ति, जे विद्यार्थिनः विद्यन्ते, जे अनुसन्धातारः सन्ति तेभ्यः सर्वेभ्यः शुभकामनाः शुभाशीर्वादं विनिवेद्य सर्वेषां कृते पुनरेकवारम् अभिनन्दनं शुभाभिनन्दनं कृत्वा पुनः विशेषरूपेण कालीप्रसन्न डॉक्टर कालीप्रसन्न सत्पथि महोदयानां शुभाभिनन्दनं विनिवेद्य
तत्र विरमामि विस्तरात्। अयं कार्यक्रमः मङ्गलमयः भवतु इति भगवतः जगन्नाथस्य सविधे प्रार्थना। धन्यवादाः, नमस्कारः। वयं कृतकृत्याः आचार्याः, भवताम् आशीर्वादेन वयं समृद्धाः। भवन्तः स्वल्पीयकालेन अस्माकं संस्कृतशास्त्रे किं नास्ति, अर्थात् सर्वमस्ति अस्माकं संस्कृतशास्त्रे। विज्ञानं, दर्शनं, रसायनं सर्वम् अत्र विद्यते। अत्र भवन्तः उपस्थापितवन्तः इति हेतोः व्यासश्री परिवार पक्षतः भवतां कृते पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। तर्हि आगच्छन्तु, वयं प्रकृतम् अनुसरामः। अद्य अस्माकं आधारपुरुषाः भवन्ति आचार्याः कालीप्रसन्न सत्पथी महोदयाः, ये तो उत्कल संस्कृत विद्युत् परिषदः सभापतयः अपि वर्तन्ते। अद्य तेषाम् आलोच्य विषयः वर्तते भारतीय ज्ञानपरम्परायाम् उपनिषदां योगदानम्। अर्थात् अस्माकं या भारतीय परम्परा वर्तते तत्र उपनिषदां कथं महत्त्वं वर्तते, वैशिष्ट्यं वर्तते, अस्मिन् विषये ते अद्य उपस्थापयिष्यन्ति। तर्हि इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् कृपया भवन्तः भवतां विषयम् उपस्थापयन्तु इति। आचार्याः। हरि ओम। ओम नमो माता पितृभ्यां, नमो गुरुभ्यो गुरुपादुकाभ्यः। भारतं भारतीं वन्दे वन्दे संस्कृतवाङ्मयं, वन्दे भारत सम्बन्धां दिव्य ज्ञान परम्पराम्। वन्दे व्यासायनन्यासं व्यासश्री ज्ञानदीपकान्, भारतीयान् महाप्रज्ञान् ज्ञान परम्परान्वितान्। वन्दनीय सभापति हरे कृष्ण सतापति, सुविदित विश्वकीर्ति चिरं विभाति। पूज्याचार्य श्री प्रमोद चंद्र मिश्र महामोद, प्रस्तावक कविवर सदा जयति, वस्तुतः अद्य नायाति। संयोजक प्रशांत कृते, समन्वयक श्री बुद्धेश्वरो राजति। नमामि सज्जनान् सर्वान्, आभासी पटल स्थितान्। अल्पज्ञ संस्कृत क्षेत्रे काली प्रसन्न नामकः, उपनिषद महत्वं च भूयिष्ठं किं वदिष्यति। परमं सौभाग्यं श्लोक शतानि गायति सुखः, ओतु दर्शनात् भवति मुखः। अभ्यासवशात् सुखः श्लोकान् गायति, किन्तु यदा बिडालं पश्यति तदा मुखः भवति भयेन कंपते। आत्मरक्षायाः उपायं चिन्तयन् बिडालस्य स्वयं आहार भवति। वस्तुतः संस्कृतं केवलं कंठस्थीकृत्य बहवः आनन्दिता भवति। संस्कृतस्य प्रयोगधारान् अविज्ञाय प्रायेण समाजे अवहेलिता, निन्दिता, अस्पृश्या भवन्ति। आत्मसुखेन कः लाभः? पठका पाठका सर्वे ये चान्ये शास्त्रचिन्तका, सर्वे व्यसनिनो मूर्खा यः क्रियावान् सपण्डितः। घोषवन्तः न बलवन्तः, क्रियावन्तः हि बलवन्तः भवन्ति। अतः प्रयत्नेन प्रयोगेण तथ्योपस्थापनेन च प्रकृष्टं शिक्षणं, यस्मात् प्रशिक्षणं तदुच्यते। परिष्कृतं सदा स्वच्छं ज्ञान विज्ञान सम्मतं, सम्यक् करोति तत्त्वेन संस्कृतमिति कथ्यते। संस्कृत विषये या व्याख्या भवति तदेव प्राचीनं, तद्विषये अहं न चिन्तयामि। यथा पूज्याचार्यवराः कथितवन्तः, भारतीय ज्ञान परंपरा नाम्ना सर्वे नृत्यन्ते किन्तु कार्यक्षेत्रे किमपि न कुर्वन्ति। वस्तुतः सम्यक् करोति तत्त्वेन संस्कृतमिति आधुनिकी व्याख्या। सम्यक्
तत्वेन करोति, सम्यक् करोति तत्वेन। अतः संस्कृतस्य प्रशंसा तो सर्वे कुर्वन्ति। तदेव जा भाषा संस्कृताख्या निखिल हितकरी, ज्ञान विज्ञान पुष्टा शिक्षा दीक्षानुकूला विविध संस्कृति धारयन्ति नित्यं धन्या परन्या कुशल गुरुगणै शिक्षणे भारतोर्भ्या पारंपर्यं वहन्ति जगति विजयते सर्वलोक प्रियात्मा। उपनिषदः शान्तिमन्त्रं सर्वे पठन्ति, भवन्तः सर्वे जानन्ति, किन्तु कार्यक्षेत्रे न आचरन्ति। तदर्थं चिन्तनीयम्। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। वयम् एवं गायन्ति, किन्तु कार्यक्षेत्रे किमपि नाचरन्ति। समाजे प्रयोग विधिः करणीय सामूहिक प्रार्थना रूपेण। ईश्वरः अस्माकं सर्वेषां मिलितभावेन सुरक्षां करोतु। सर्वे मिलित्वा भोजनं कुर्वन्तु। समाजे कोऽपि अनाहारेण उपवासेन न तिष्ठतु। सर्वे शक्तिशालिनः भवन्तु, केऽपि अस्वस्थाः दुर्बलाः न भवन्तु। सर्वे तेजस्विनः भवन्तु। ज्ञानस्य सदुपयोगं कुर्वन्तु। परस्परं प्रति विद्वेषः मास्तु। सर्वे सुखेन शान्त्या च निवसन्तु। जे एतादृशं शान्तिमन्त्रं पठन्ति ते व्यवहारेण अवश्यं शान्तिमन्त्रस्य अर्थं पालयन्ति। प्रथमतः एतदेव चिन्तनीयं। वयम् उपनिषदां महत्त्वं तु वर्णयामः। भारतीय ज्ञान परंपरायां उपनिषद महत्त्वम् उपनिषदां योगदानम् इति शीर्षकम् अस्ति। अत्र बिंदु चतुष्टयम् किं नाम भारतीयं च तत्र का वा परंपरा का तत्रोपनिषद नाम महत्त्वं किं ततः पुनः विशेषतः ज्ञानं किं पुनः भारतीयं ज्ञानं किं प्रजानां भरणाच्चैव मनोर्भरत उच्यते पालितं भारते नेति ख्यातं वैश्विक भारतं। वस्तुतः केवलं सम्प्रति यदेव मानचित्रेण भारतं दृश्यते तदेव न भारतम् आसीत्। प्राचीनं विश्वभारतं विशालम् आसीत्। ज्ञानं तत्त्वार्थ संबोध यथार्थ रहस्यस्य सम्यक् बोधः अवगमनं हि ज्ञानं। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः। पुनश्च ज्ञानिनः मनुजः सत्यं किन्नुते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः। अतः केन प्रकारेण ज्ञानस्य प्रसारः करणीयः? सचेतनात्मिका बुद्धिः ज्ञानं। यथार्थ विषयकं तथ्यं हि ज्ञानं। भारतीयं ज्ञानं नाम भारतीय भारत विषयकं भारतस्य गर्व गौरवास्पदं सांस्कृतिकं ऐतिहासिकं भौगोलिकं सामाजिकं ज्ञानम्। आधुनिकमतेन भारतस्य साम्प्रतिक प्रगति निमित्तम् अपेक्षितम् आवश्यकं ज्ञान नाम विचारधारा। अहिंसा परमो धर्म सर्वधर्म समानता स्वभूमे संस्कृते रक्षा भारतवर्ष चिंतनम। ज्ञान विज्ञान तत्वानां मूलं स्रोतो हि भारतम्। भारत ज्ञान सर्वस्वं संस्कृतेन प्रकाशितम्। चिन्तयन्तु अस्माकं सम्प्रति घोषः वर्धते वसुधैव कुटुम्बकम्। किन्तु वसुधैव कुटुम्बकम् इति कुतः आगतं तद्विषये विचार वैषम्यं दृश्यते। सामवेदान्तर्गत महोपनिषदि 6 अध्याये 170तमे श्लोके स्पष्टं लिखितम् अयं बन्धुरयं नेति गणना लघुचेतसाम् उदार चरितानान्तु वसुधैव कुटुम्बकम्।
परवर्तिन समये महाभारते पंचतंत्रे हितोपदेशे एषः श्लोक पाठान्तरेण परिवर्तितः। अयं निजः परो वेति गणना लघुचेतसाम् इति वयं सम्प्रति कथयामः, किन्तु वस्तुतः उपनिषदे सामवेदान्तर्गत महोपनिषदे स्पष्टतया लिखितमस्ति अयं बन्धुरयं नेति गणना लघुचेतसाम्। उदार चरितानां तु वसुधैव कुटुम्बकं समग्रं विश्वं प्रति एतद् वाक्यम् उपनिषद् वाक्यम् अवश्यं स्पृहणीयम्। पुनः परंपरा परंपरा इति सर्वे कथयन्ति, किन्तु परंपरा प्रथा इति केचन वदन्ति। वस्तुतः पूर्वेभ्यः पुरुषेभ्यो जा धारा संस्कृतिवाहिनी परंपरा परमपरमविच्छिन्ना परंपरेति कथ्यते। भारतीय संस्कृति अतीव महनीया विश्ववारा, सा संस्कृति विश्ववारा। भारतस्य सांस्कृतिक धारा मनोज्ञा, सामाजिक परंपरा महत्वपूर्ण। लोकेषु शांति मैत्री संहति प्रतिष्ठार्थम तथा च नैतिक मूल्यबोध जागरणार्थम परंपरा प्रचलति। पूर्व पुरुषान् अनुसृत्य परवर्तिनः उत्तर पुरुषाः जां श्रृंखला धाराम् अविच्छिन्न भावेन पालयन्ति तामेव परंपरा इति वदन्ति। श्रद्धया आनंदेन च परस्परं मिलित्वा स्मृतिं चारयन्ति, अतीतं गौरवं चिन्तयन्ति, भाविनो दयदान् प्रोत्साहयन्ति, स्वयं सुखम् अनुभवन्ति च। विशेषतः गुरु शिष्य प्रश्नोत्तर क्रमेण विधि निषेध व्यापारेण सह अध्यात्म विद्यायाः सर्वाः शंकाः उपनिषद् वाङ्मयं निवारयति। अधिकन्तु समाजस्य कृते यत् आवश्यकं तदेव प्रकाशयति उपनिषद् वाङ्मयम्। अवश्यम् ईशकेन कठ प्रश्न मुंड मांडुक्य तित्तिरिः ऐतरेयं छान्दोक्यं च बृहदारण्यकं 10 श्वेताश्वतरोपनिषत् इति 11 संख्याकाः उपनिषदः आदि शंकराचार्येण व्याख्याताः। अतः एता एव प्रसिद्धाः असंख्याकाः उपनिषदः सन्ति। बहूनाम् उपनिषदाम् उल्लेखः विविधेषु स्थलेषु दृश्यते, तथापि प्रसिद्धाः लोकप्रियाः उपनिषदः सन्ति कलि संतरणोपनिषत्, नृसिंह तापिनी उपनिषद, याज्ञवल्क्योपनिषद, जाबालोपनिषद, निर्वाणोपनिषद, परमहंस परिव्राजकोपनिषद, भिक्षुकोपनिषद, अवधूतोपनिषद, योग चूड़ामणि उपनिषद, महोपनिषद, ऋषिखी ब्रह्मणोपनिषद, अद्वय तारकोपनिषद, पाशुपत ब्रह्मोपनिषद, प्राणाग्निहोत्रोपनिषद, ध्यान बिंदुपनिषद, अक्षमालिकोपनिषद, रुद्राक्ष जाबालोपनिषद, अल्लोपनिषद इति अथर्ववेदस्य भागे विद्यते। आधुनिक युगे अरविन्दोपनिषद इति उपनिषद सुलभः भवति। मुण्डकोपनिषद वाक्यं भारतेन हि धारितं सत्यमेव जयते हि अशोक स्तंभ शोभितं। भारतस्य ध्येय मंत्र राष्ट्रीय मंत्रः सत्यमेव जयते। एतत् वाक्यं मुण्डकोपनिषदि प्राप्यते। सत्यमेव जयते नानृतं सत्येन पन्था विततो देवयानः येना क्रमन्त्रिषयो ह्यप्तकामः यत्र तत्सत्यस्य परमं निधानम्। मुण्डकोपनिषद् यद् वाक्यं लिखितमासीत् तदेव भारत सर्वकारेण अस्माकं भारतीय शासन प्रतीक रूपेण अशोक स्तंभस्य अधोभागे लिखितमस्ति। सर्वे अपि एतत् उपनिषत् वाक्यम् आधारितं रूप्यकं मुद्रापत्रकं सर्वे धारयित्वा भ्रमन्ति। अतः सर्वे एव उपनिषद् वाक्यं प्रचारयन्ति। वस्तुतः उपनिषत् तु महत् तत्त्वम्। उपनिषद् वाङ्मये सांप्रदायिक सद्भावना अपि महीयसी। संसारे उपनिषद् वाङ्मयम् अशेषं गौरवम् आवहति। सुधीयः स्वविचारानुसारम् उपनिषदां मौलिकतत्त्वं सारं च अनुभूय समाज कल्याणार्थं विनियोजयन्ति। उपनिषदां कालनिरूपणं
संख्या समवायं भाषा वैभवं ज्ञान प्राचुर्यं च गवेषका विविध भावेन उपस्थापयन्ति। परंतु वर्तमान काले उपनिषद वाङ्मयस्य समाजं विश्वं प्रति महती उपादेयता विद्यते। तद्विषये सुखकरेण उपायेन समुपस्थापनमेव सर्वेषां विदुषां परमं कर्तव्यम्। प्राचार्य हरेकृष्ण शतपथी महोदय प्रणीतं संस्कृत साहित्यस्य इतिहास पुस्तकम् उपनिषद विषये स्पष्टतया बहु तथ्यं प्रसारयति। तदेव पुस्तकं यः पठिष्यति सः सर्वं ज्ञातुं पारयति। वस्तुतः महत्त्वं भारतीय दर्शनस्य मौलिकं प्रामाणिकं च स्रोतः भवति उपनिषद वाङ्मयम्। तदपि वेदांत दर्शन नाम्ना प्रसिद्धम्। अस्मिन्नेव अध्यात्म विद्यायाः सर्वविधाः रहस्यपूर्णाः विषयाः वर्णिताः। उपनिषद वाङ्मये भारतीय महर्षिभिः आत्मज्ञान ब्रह्मज्ञान सृष्टि ज्ञानानां तथा ब्रह्म विद्यायाः निगूढ़ रहस्यात्मक मधुर मंजुल समावेश संपादित। वेदानां सार निर्यास रूपेण उपनिषद वाङ्मयं तत्त्वविद्भिः अंगीकृतं प्रशंसितं च। उपनिषदां महत्त्वं वैशिष्ट्यं च प्रशस्य पाश्चात्य दार्शनिक शोपेनहर लिखति समग्रे धरातले उपनिषद तुल्यं किंचिदपि मंगलमयम् आनंदविधायकं शास्त्रं नैव विद्यते। एतदेव मम जीवनस्य सांत्वनामूलकं वृत्तं तथैव मृत्योः परमपि तृप्तिपदम्। व्यावहारिके जगति मानव जीवनस्य पूर्णता प्राप्तये आभिमुख्यं प्राधान्येन उपनिषद वाङ्मये सन्निवेशितम्। संसारे यावन्तः ग्रन्थाः सन्ति तावत् उपनिषद वाङ्मयम् अधिकृत्य सर्वाधिकाः टीकाः टिप्पण्यश्च प्रणीताः। उपनिषद ग्रंथ नामकरणस्य सार्थकता। उपनिषद इति पदस्य प्रयोगः वैदिक साहित्ये प्राचीन कालादेव उपलभ्यते। यत्र शतपथ ब्राह्मणे छान्दोग्योपनिषदि बृहदारण्यकोपनिषदि ऐतरेय ब्राह्मणे कौशितकी ब्राह्मणे तैत्तिरीयोपनिषदि च गूढ़ज्ञान प्रतिपादकं रहस्यार्थं सूचयति। टीकाकारे उपनिषद व्युत्पत्ति विविध भावेन कृता दृश्यते। भवन्तः प्रायतः जानन्ति। समयस्य स्वल्पता कारणात् अहं संक्षिप्य वदामि। उपनिषद क्विप् उपनिषदति प्राप्नोति ब्रह्मात्म भावः अनया ब्रह्म विद्यायां तत्प्रतिपादके वेद शिरोभागे वेदान्ते च पीठो राजमार्गे भवसागरस्य मोहं मायाम् अज्ञातां च दूरीकृत्य परमात्मना सह मेलनम् इति सारः। आदि शंकराचार्यः प्रतिपादयति यथा इमां ब्रह्म विद्यां उपजन्ति आत्मभावेन श्रद्धा भक्ति पुरसरा सन्तस्तेषां गर्भ जन्म जरा रोगाद्यनर्थ उगम निशातयति परं वा ब्रह्म गमयति अविद्या संसार कारणम् अवसादयति विनाशयति इति उपनिषद। उपनियतमात्मानं ब्रह्म पास्तद्वयं ततः निहन्त्य विद्यां तज्जं च तस्मादुपनिषद भवेत्। एवं प्रकारेण उपनिषदः व्याख्या संज्ञा निरूपणं भवति। उपसमीप्येन नितरां निधाय अंतर्धाय सिदन्ति प्राप्नुवन्ति परं ब्रह्म जया विद्यया सा उपनिषद। वामन शिवराम आप्ते महोदयेन अपि व्याख्या कृता। अमरकोशे अस्ति धर्मे रहस्योपनिषद स्यात्। मैकडोनेल महोदयेन उक्तम् उपनिषत्तु शिष्योपवेशः गुप्त सिद्धान्तः गूढ़तत्त्वानां पुस्तकम्। ओल्डेनबर्ग मतेन उपनिषत् नाम उपासना। डायसन मतेन गूढ़ शब्द गूढ़ ग्रंथ गूढ़ उपदेश। हॉपकिन्स मतेन संसारस्य उपकारकः ग्रंथ विशेषः। विशेषतः सार्वजनिक संप्रदाय प्रियता। उपनिषत्सु नास्ति कश्चित् पक्षपात विचारः नास्ति च कश्चित् गोष्ठी विचारः। सांप्रदायिक मतवादः परवर्ती तथा मानवकृतश्च। वस्तुतः उपनिषद सर्वधर्म समानत्वं व्याख्याति।
सीतानाथ तत्वभूषण महोदयेन प्रकाशितम् उत्तम विचारेण उदार विचारेण सांप्रदायिकीं हीनां निकृष्टां च भावनां विहाय अर्वाचीनानाम् उपनिषदामपि सार्वजनिकं हितं ग्रहणीयम्। स्वभावेन धर्मनिष्ठ मुगल राजकुमार दारासिको ख्रीष्टीय सप्तदश शतके उपनिषदां भाषान्तरं फारसी भाषायां प्रथमतः कारितवान्। चत्वारिंशदधिक षोडशतमे ख्रीष्टाब्दे कश्मीर यात्रावसरे उपनिषदां कीर्तिं स श्रुतवान्। ततः फारसी भाषानुवाद भूमिकायां एष लिखति पुराणस्य अध्ययने यत् अनुद्घाटितं रहस्यमयं तथ्यम् अनुभूतं तद्विषये पूर्णतया जिज्ञासा न शान्ता। अनन्तरं उपनिषद ग्रन्थानाम् अध्ययनेन अनुशीलनेन च अद्वैत तत्व रहस्यानाम् उन्मोचनं जातम्। एष उपनिषद प्रियः उपनिषद समूहं दैव रहस्यानां भण्डागारम् इति प्रतिपादितवान्। फारसी भाषायां सिर्रे अकबर नाम्ना प्रसिद्धोऽयं ग्रन्थः महत् रहस्यपुञ्जमिति विभाति। उपनिषद रहस्यं हि पुराणे लुक्कायित गूढ़ रहस्यपूर्ण पुस्तकमेव किताबीं मुक्नीन् नाम्ना वर्णितम्। दारासिको अनेकासाम् उपनिषदां फारसी भाषायाम् अनुवादं कारितवान्। उपनिषद शब्दः फारसी भाषायाम् औपनेखत् इति उच्चार्यते। एन्क्लेव्टिव् टु परेन् एन क्रोइनेल दु परेन नाम्ना कश्चित् विद्वान् लाटिन भाषायां अनुदितवान्। एषः अनुवाद अतीव प्रभावशाली आसीत्। तदनन्तरं बहुषु प्राच्य पाश्चात्य भाषासु उपनिषदाम् अनुवाद विहितः। दारासिको सम्पादितं फारसी संस्करणं, पेरो सम्पादितं लाटिन संस्करणं, सोपेहन सम्पादितं जर्मनी संस्करणं मुस्लिम ख्रीष्टीय संप्रदायेषु प्रभावपूर्णानि आसन्। सोपेनहरस्य विचारेण उपनिषद वाङ्मयं विश्वस्य निगूढ चिन्तनस्य परिणामः। तैत्तरीय उपनिषद दृष्ट्या एष आदेशः, एष उपदेशः, एतत् अनुशासनम्, एषा वेदोपनिषद एवं उपासितव्यम्। एतत् तथ्यजातं आधारीकृत्य विशेषतः पुराण बाइबेलादि धर्मग्रन्थेषु ईश्वरीय वाणी रूपेण प्रकाश उपलभ्यते। सत्यं वद धर्मं चर इति वयं तु वदामः। अन्तिमे भागे अस्ति एष आदेशः। एवं एष आदेशः, एषा वेदोपनिषद एवं उपासितव्यम्, एतत् अनुशासनम् इत्यादीनि सर्वाणि प्रभावशैली रूपेण पुराणे बाइबल ग्रन्थे प्रतिपादितम् अस्ति दृश्यते। अतः छान्दोग्योपनिषदि स्पष्टतया लिखितम् एकमेवाद्वितीयम्। तद् विषयम् अधिकृत्य पुराणे लिख्यते कुल हु अल्लाहु अहद ब्रूहि स अल्लाह एक एव। छान्दोग्योपनिषदि यत् लिखितम् अस्ति एकमेव अद्वितीयम्, तत् अरबी भाषायाम् अनुदितं कुल्लहु अल्लाहु अहद। आचार्य विनोबा प्रणीत कुरान सार पुस्तके वैदिक भक्ति मार्गेण श्वेताश्वतरोपनिषदां बहुनां मंत्राणां उद्धारं तत्र कृतवान्। विनोबा भावे कथयति वस्तुतः श्वेताश्वतर उपनिषदः बहूनि वाक्यानि कुराणे सन्निवेशितानि। कालात्मयुक्तानि अधितिष्ठत्येक ईशते देव एकः एषः देव प्रदिशो न सर्वा जो देवो अग्नो जो अक्षु ज एको जालवान् एको हि रुद्र न द्वितीयाय तस्थु द्यावा भूमि जनयत् देव एक दिवि तिष्ठत्येक ज एको वर्णो बहुधा शक्तियोगा यो योनिम् अधितिष्ठत्येक एवं क्रमेण एको बहुनां जो विदधाति कामान् एको हंस भुवनस्य मध्ये एतानि सुक्तानि आधारीकृत्य पुराण धर्मग्रन्थ पल्लवित। अल्लोपनिषद नाम्ना एकः ग्रन्थः दृश्यते।
संभवतः अर्वाचीनायां सत्यां उपनिषदि अस्यां परम ब्रह्मण महत्वं वर्णितं। परमेश्वरस्य अल्लाहस्य स्तुति अत्र वर्णिता। सांप्रदायिक सद्भावना प्रेरणादायिनी एषा अल्लोपनिषद नगेन्द्रनाथ बसु महोदयस्य विश्वकोशे पुनरपि एच विद्यार्थी संपादिते मुहम्मद इन वर्ल्ड स्क्रिप्चर्स पूर्णचंद्र ओडिया भाषाकोश मध्ये वेद बाइबल एवं पुराण धर्मग्रंथ मध्ये अल्लोपनिषदः उदाहरणं दृश्यते। अस्मल्लाम इल्लो मित्रा वरुणादिभ्यः निधत्ते इलल्ले वरुणो राजा पुनर्ददुः होतारमिन्द्रो हवितारमिन्द्रो महासुरेन्द्रः अल्लो ज्येष्ठं श्रेष्ठं परमं पूर्णं ब्रह्माणं अल्लाम अदल्लाबुकम एककम अल्लाबुकनिखातकम ओम अल्लाह इलल्लाह अनादि स्वरूपाय अथर्वाणम इयामाहु ह्रीं जनान पशून सिद्धान जलचरान अदृष्टं कुरु फट असुर संहारिणी हुं ह्रीं अल्लो रसोलो महमदरकम बरस अल्लो अल्लम इलल्लेति लल्लाह शब्दस्तो महानिधि पुस्तके एवं वर्णितम् अल्ला अल्यते इत्यल क्विप अले भूषायां गृह्णाति बालम अल ला क मातरि अलतिते अल पर्याप्त लाति सर्वान अत्ति गृह्णाति जानाति वा सर्वज्ञायां सर्वभक्षिकायां परमा परमात्म देवतायां सा च अथर्ववेदे अल्लाले इत्यादि सुक्ते प्रसिद्धा। अरूपस्य निराकारस्य ईश्वरस्य वर्णना केनोपनिषदि वर्तते। तत्र संप्रदाय की भावना नास्ति। यत् मनसा न मनुते चक्षुषा न पश्यति न तत्र चक्षुर्गच्छति न वा गच्छति न मनः। कठोपनिषदि अपि स्पष्टं लिखितम् अशरीरं शरीरेषु। मुंडकोपनिषद लिखितं तं पश्यते निष्कलं ध्यायमानः अशब्दम स्पर्शम रूपम अव्ययम तथा रसं नित्यमगन्धवच्च कठोपनिषदि वर्णितम्। छान्दोग्योपनिषदि प्रथमे मंत्रे लिखितमस्ति ओम इत्येतदक्षरं उद्गीतमुपासते। एतत् तथ्यं जोहन रचित सुसमाचारे बाइबल न्यू टेस्टामेंट मध्ये अद्वैत सत्य ईश्वर इति वर्णितम्। तमसोमा ज्योतिर्गमय इति अवलम्ब्य पुराणे वर्णितं सृष्टि नियंता सर्वज्ञ सर्वशक्तिमान अंधकारात् प्रकाशं प्रति नयति यः स एव अखिल लोकपालकः अल्लाह। एवं क्रमेण रहस्यं वर्तते। तैत्तरीय उपनिषदि एकादशस्य अनुवाकस्य मातृदेवो भव पितृदेवो भव इत्यादयः सर्वान् प्रेरयन्ति। बाइबल बुक ऑफ मार्क माध्यमेन छान्दोग्योपनिषदः वाक्यानि तत्र गृहीतानि। एकमेव अद्वितीयं हे ईश्वरालय शृणु स एव ईश्वर एक अस्माकं सदा प्रभु। पुरातन नियमे ओल्ड टेस्टामेंट लिखितमस्ति अहमेव सदा प्रभु मां विहाय न कोऽपि त्राणकर्ता। अस्माकम् उपनिषद वाक्यं तदेव ख्रिस्टीयैः अंगीकृतम्। धार्मिक जगति सांप्रदायिक प्रभावेन मूर्ति पूजनेन स बहुदेवताराधना दृश्यते किन्तु श्वेताश्वतरोपनिषद मतेन एतत् नोचितम्। एको हि रुद्रो न द्वितीयाय तस्थो ज इमां लोकानासित ईशनिभिः। ब्रह्म परिचयं तैत्तरीयोपनिषद ददाति जतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभि संविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति। पुराणे लिखितमस्ति स एव अल्लाह च त्वाम् असृजं भोजयति पुनः मारयिष्यति। एष सर्वेश्वर एष सर्वज्ञ एषोऽन्तर्यामी एष जोनि सर्वस्य प्रभवाप्योऽसो हि भूतानां। माण्डूक्योपनिषद वाक्यं स्मरति। एकं सद्विप्रा बहुधा वदन्ति एतत् तथ्यम् इस्लाम दर्शनेन स्वीकृतम्।
पुनरपि मुण्डकोपनिषदः वाक्यं दिव्यो ह्यमूर्त पुरुष श्वेतास्तर उपनिषदः वाक्यं न तस्य प्रतिमा चास्ति यस्य नाम महज्जसः। युष्माकं संप्रदाय समूह वस्तुतः एक एव अहमेव युष्माकं पालयिता अतः मामेव शरणम् आगच्छत ममेव उपासनां कुरुत। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति तत्त्वम् आगच्छति। सर्वोपनिषदो गावदुग्धा गोपालनन्दनः तथा उक्तमस्ति श्रीमद्भगवद्गीतासु उपनिषत्सु योगशास्त्रे श्रीकृष्णार्जुन संवादे। सर्वाः उपनिषदः अस्माकं श्रीमद्भगवद्गीतायां सूक्ष्मरूपेण परिपूर्णाः सन्ति। अतः गीतायाः अध्ययनमेव उपनिषदां सम्यक् अध्ययनं। गीतायाः तत्त्वं सर्वे गीता सुगीता कर्तव्या। यदि गीतायाः प्रति श्लोकं सम्यक् आचरयिष्यति कश्चित् जनः तर्हि स एव उपनिषदां महत्त्वम् अनुभवितुं समर्थः भविष्यति। इस बाइबल मतेन ईश्वरस्य प्रतियोगी नास्ति। निज सुखाय रजत सुवर्णमय देव प्रतिमा निर्माणं नोचितं स एक एव प्रभुरद्वितीयः। कठोपनिषदि स्पष्टतया उक्तम् आश्चर्यो वक्ता कुशलोस्य लब्धा आश्चर्यो ज्ञाता कुशलानुशिष्टः। एवं क्रमेण भवन्तः चिन्तयन्तु अस्माकं संस्कृतं कीदृशं महत् तत्त्वपूर्णम्। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्युजम्। अग्निमीळे प्रथमतः ईळे इति क्रियापदम् अस्ति। अग्निमीळे विष्णु सहस्र नाम पुस्तके अस्ति विश्वं विष्णुर्वषट्कारो। एवं क्रमेण चिन्तयन्तु महमदीयाः जनाः कथयन्ति बिस्मिल्लाहि रहीमन् रहीम्। मूलं संस्कृततः तदेव तथ्यं गृहीतं। विश्वमिलेऽहमहरहो नान्यं विश्वम् इले अहम् अहरः न अन्यं विश्वव्यापकं परमेश्वरम् अहम् इले न अन्यम्। एतत् तथ्यम् उपनिषद्मूलम्। अतः यस्तु सर्वाणि भूतानि आत्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते। ईशोपनिषद वाक्यम्। तमेव विदित्वाति मृत्युमेति नान्यपन्था विद्यते नाय। उपनिषद मध्ये यत् किमपि वर्णितमस्ति तदेव विदित्वा अन्यत्र गमनं न भवेत्। विश्वबन्धुत्वं सर्वभूतप्रियता परमेश्वर एक एव इति चिन्तनादिकम् उपनिषदाम् अन्तःस्वरं प्रकाशयति। मन्ये समयः सञ्जातः तथापि संक्षेपेण समापयामि। उपनिषद समूहस्य साग्रहं समुपासनं कर्तव्यं सज्जने नित्यं विश्वकल्याण हेतवे। उपनिषद समूहस्तु वेदांत सार उच्यते। गुरुपदेशमात्रेण शिष्य संशय नाशकः। अध्यात्म ब्रह्म विद्यायाः शंका नाशन कारणम् उपनिषद समूहेषु तत्वतः प्रति किमपि श्रूयते न श्रूयते नेटवर्क् न श्रूयते न श्रूयते।
नेटवर्क समस्या आगच्छति प्रायशः। न श्रूयते। करिए। सर समाप्तं वा? म्यूट् अस्ति। ओ म्यूट् अस्ति सर, म्यूट् अस्ति खाली प्रसन्न। अनम्यूट करोतु महोदय। अत्र अन्तर्जाल विच्छिन्नः जातः। अन्तर्जाल विच्छिन्नः जातः, तदर्थम्। अच्छा अस्तु सर, इदानीं पुनश्च समाप्तवान्। पुनरपि आवश्यकं किमपि? उपसंहारं कथयन्तु। उपसंहारमेव स्थापयन्तु। उपसंहारं वस्तुतः उपनिषद तो महनीय तत्व सम्बलितम्। उपनिषदां सारः सर्वे अनुसरणीयः। सर्वे यदि उपनिषद महत्त्वं ज्ञास्यन्ति, कर्मक्षेत्रे व्यवहरिष्यन्ति, तर्हि संस्कृतस्य भूयान् प्रचार भविष्यति, संस्कृतस्य समृद्धि भविष्यति, भारतीय ज्ञान परंपरायाः प्रसार भविष्यति। उपनिषद समूह भवति वेदांत सारः। गुरूणां परामर्शेन उपदेशेन छात्राः अधुना ये संस्कृतानुरागिणः सन्ति, ते उपनिषद तत्त्वं साक्षात् बोद्धुं न समर्था भविष्यन्ति। तथा प्रोफेसर हरेकृष्ण सदपति महोदयाः सन्ति, तादृशानां महापुरुषाणां सान्निध्यं गत्वा उपनिषद्कै समीपं गत्वा निश्चितभावेन अध्यात्म विद्यायाः शंका समाधानं यदेव भवति उपः महत्त्वं, तथैव सर्वासां शंकानां समाधानम् उपनिषद माध्यमेन आदर्श गुरवः अपि संस्कृतज्ञाः एव समाधानं करिष्यन्ति। अतः उपनिषद तत्त्वतः प्रतिपादितम् अध्यात्म ब्रह्म विद्यायां शंकानाशन कारणं स्वनाम प्रथितैः सर्वैः नाना ज्ञानोपदेशकैः प्राचीनैः नूतनैः ग्रन्थैः संशयः मुच्यते नृणाम्। प्राचीनैः नूतनैः ग्रन्थैः अर्वाचीनैः ग्रन्थैः अपि उपनिषद विषयक संशयः अपि दूरं गमिष्यति। वैश्विकं चिन्तनं अस्माकं वैश्विकं चिन्तनं यथा वसुधैव कुटुम्बकम् इति उपनिषद वाणी सर्वत्र भारत प्रशासनं वयं सर्वे तो प्रचारयामः। तदेव अयं बन्धु अयं नेति गणना लघुचेतसाम्। अहं गतदिवसे प्राप्तवान् महोपनिषदि एतत् तथ्यमस्ति। वयं तो सर्वत्र कथयामः पंचतंत्रे हितोपदेशे अस्ति, किंतु उपनिषद वाक्यम् उदार चरितानां तो वसुधैव कुटुम्बकम्। एतत् उदारं चिन्तनम् अन्यत्र कुत्र नास्ति। एतत् महनीयं चिन्तनम् उपनिषदः प्रसिद्धं फलं बहुमूल्यं दुर्लभ्यं फलं भवति। अतः वैश्विकं चिन्तनं ब्रह्म विद्या शिक्षण साधनं सांप्रदायिक सद्भाव पोषणं भूरिकीर्तितम् उपनिषद रहस्यं तो सर्वे जानन्तु तत्त्वतः उपनिषद सहायेन विश्व शान्ति भवेत् ध्रुवम्। उपनिषदां प्रचारेण अवश्यं विश्व शान्ति भविष्यति। यतः वयम् उपनिषद वाक्यं धारयामः, सत्यमेव जयते पुनरपि वसुधैव कुटुम्बकम्। एतद् वाक्यद्वयमपि सर्वेषां दुःखानां सर्वेषां मनोभावानां परिवर्तनं समाधानं कर्तुं समर्थं भविष्यति। अस्तु, मत्कृते सुखकर अवसर प्रदत्तः। अज्ञानेन मया यत्किमपि कथितं तदर्थं क्षमा प्रार्थनां करोमि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। हरि ओम तत्सत्। भवताम् अज्ञानमेव अस्माकं ज्ञानदीपः। अतः तत्र कश्चन सन्देहः नास्ति। अस्तु, प्रशान्तमहोदय अग्रे सारयतु।
अस्तु। वस्तुतः अस्माकं आधारपुरुषाः सरल संस्कृतेन सम्यक् अत्र उपस्थापितवन्तः। तत्र परवर्ती समय व्याख्यानस्य अवसरः नास्ति, यतोहि ते व्याख्यानस्य सारांशः परिशेषे अपि ते उपस्थापितवन्तः। अस्तु, आचार्याणां कथनस्य आशयः अस्ति संस्कृतं तु सर्वे प्रशंसन्ति, परन्तु संस्कृतस्य उन्नतये तत्र किमपि ते कार्यं न कुर्वन्ति। इति हेतोः वयं संस्कृतस्य यदि रक्षकाः भविष्यामः, संस्कृतस्य प्रचाराय प्रसाराय यदि कार्यं कुर्मः, तर्हि अस्माकं भारतीय संस्कृतिः सुरक्षिता भविष्यति। अत्र आचार्याः तत्र भारत किंग नाम भारतीयत्वं, पुनश्च किंग नाम ज्ञानं, पुनश्च का नाम परंपरा, तत्र किंग नाम तत्र उपनिषद, तत्र के बाकाः मुख्य उपनिषदः सन्ति, येषाम् 11 उपनिषदाम् उपरि आचार्येण शंकरेण व्याख्या विहिता। तस्मिन् विषये ते अत्र सम्यक् उपस्थापितवन्तः। अर्थात् तत्र यथा परिशेषे ते उक्तवन्तः, अयं निजपरवेति वयं तु कथयामः, वस्तुतः सामवेद संबंधी महोपनिषदि अयं मंत्रः विद्यते, अयं बन्धु अयं नेति। अत्र सर्वे न जानन्ति, ते अत्र उपस्थापितवन्तः। सत्यमेव जयते, पुनश्च उपनिषदः गूढ़ं ज्ञानं रहस्य विद्या ब्रह्मप्राप्ति विद्या। तत्र उपनिषद किप् प्रत्ययेन कथम उपनिषदः, उपनिषद शब्दस्य निष्पत्तिर्भवति, यस्य आक्षरिक अर्थः कः वर्तते, अस्मिन् विषये ते सम्यक् उपस्थापितवन्तः। वस्तुतः सर्वधर्म समन्वयं प्रतिपादयति उपनिषद। अस्मिन् प्रसंगे ते दाराशिको कथम उपनिषदाम् अनुवादं कारितवन्तः कृतवान्, अस्मिन् विषये ते सम्यक् अत्र उपस्थापितवन्तः। अस्तु, अत्र तेषां व्याख्या अत्यन्त मनोरमा हृदया आसीत् इत्यत्र नास्ति सन्देहस्य लेशः। उपनिषदः यद् महत्त्वं ते अत्र प्रतिपादितवन्तः इति हेतोः तेषां कृते अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अद्य बहवः विद्वांसः अत्र गवेषकाः समुपस्थिताः सन्ति। यथा अत्र अहं पश्यामि, अस्माकं रायगंज विश्वविद्यालयतः बादल देव शर्मा, पुनश्च अत्र विवेकानंद सेठी, विभूतिभूषण महोदयाः, विश्वनाथ महातो दिल्लीतः, अस्माकम् आचार्याः तिरुपतितः सी ललिताराणी महोदयाः, चंदन महांती, डॉक्टर देवाशीष पाणिग्राही, डॉक्टर सुनेली देई महोदया, तत्र गंगाधर मेहर विश्वविद्यालयतः डॉक्टर विराज कृष्ण मिश्र महोदयाः, डॉक्टर सूर्यकांत, अपि च गगन चंद्र देव महोदयाः सबंग महाविद्यालयतः, झारखंडतः गतिकृष्ण पाणिग्राही महोदयाः, पाटलिपुत्रतः गौरीशंकर चौधरी महोदयाः, तत्र केरलतः इंदिरा कृष्ण कुमार के, अपि च कामाक्षी चन्नेल, लक्ष्मीचांद लक्ष्मी चंद बिस्वाल, लक्ष्मीकांत सरंगी महोदयाः, पुनश्च केरलतः नारायण नंबोदरी महोदयाः, प्रफुल्ल कुमार साहू, तत्र सावित्री सत्पथी महोदयाः मातृकल्पाः। अत्र अस्य कार्यक्रमस्य निर्देशकाः उमाकांत पंडा महोदयाः अस्य अत्र संयोजिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यो अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां प्रतिपादयामि। अत्र विभूतिभूषण अत्र वर्तते, इदानीं मुखं दर्शयति। अस्तु, स्वागतं भवताम्। अस्तु, इदानीम् आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति, अस्मिन् विषये यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते कृपया अत्र उपस्थापयन्तु। आचार्यः। अस्तु, अस्माभिः अद्य कृतकृत्यतया सम्प्रार्थ्यन्ते आचार्यः कालीप्रसन्न सत्पथी महोदयाः
कदाचित पुनश्च आगामिनी कार्यक्रमे आंचलिक भाषा मुररीकृत्य संस्कृत शब्दानां निर्माण कथं भविष्यति तदुपरि एव ते चर्चां करिष्यन्ति। अतः इदानीं तु भारः अस्माभिः प्रदत्तः, मन्ये शिष्याणां भारः गुरु साक्षात् एव स्वीकुर्वन्ति गुरवः। अतः आगामिनि काले तत् श्रोष्यामः। आगामिनि भानुवासरे अस्माकं युवानः विद्वांस न्यायशास्त्रस्य एव कृष्णपद दास अधिकारिणः तेव न्यायशास्त्रे शब्दबोध प्रक्रिया मुररीकृत्य तत्र विशेषत्व इत्यस्य गुरुत्वं किं तस्मिन् विषये चर्चां करिष्यन्ति। गुरुत्वपूर्ण विषयः अद्य तु आचार्याणां कालीप्रसन्न सत्पथि महोदयानां भाषणं श्रोतुं पुनश्च तेषाम् उपरि या श्रद्धा वर्तते तां श्रद्धां प्रकटयितुं बहवः वरिष्ठाः विद्वांसः प्रायशः पश्यन्तु भारतस्य सर्वेषु राज्येषु विद्वांसः अद्य सन्ति। 22 जनाः सन्ति नाम 22 राज्यस्य एव प्रतिभागिनः सन्ति। अतः एव एतादृशी श्रद्धा अपेक्षते। आचार्याणां क्षोभः अस्माभिः ज्ञातः। वयं तावत् संस्कृतम् इति प्रचारयामः किन्तु वस्तुतः संस्कृतस्य किमपि न कुर्मः इति आचार्याणां क्षोभः। अतः ये गवेषकाः सन्ति ते गवेषकाः अवश्यं कथा संस्कृतं सदा सर्वदा सर्वेषु शास्त्रेषु उत्तमं स्थानं स्वीकरिष्यति तदर्थमेव गवेषणं कुर्वन्तु। गवेषणायाः विषयवस्तु तथैव भवतु येन जनाः अपि चिन्तयिष्यन्ति वा स्वीकरिष्यन्ति वस्तुतः संस्कृतस्य आवश्यकता वर्तते। तदर्थं ये आचार्याः सन्ति तेषां सम्मुखे उषित्वा उपनिषत् शब्दस्य यथा व्युत्पत्ति आचार्यैः कृता तथैव गुरूणां नाम ये वस्तुतः गुरवः जेतु लेक्चर भवन्ति प्रोफेसर भवन्ति तत्र न गच्छन्तु। ये गुरवः सन्ति ये तावत् शास्त्रीयाः विद्वांसः सन्ति तलस्पर्शिनः सन्ति तत्र गत्वा केषु केषु स्थलेषु एव अपेक्षते इदानीं तु अस्माकं भारतीय ज्ञान परम्परानुसारेण गवेषणम्। अस्माकम् आयुर्वेदेन सह अर्वाचीन चिकित्सा शास्त्रस्य, ज्योतिर्विज्ञानेन सह अर्वाचीन चिकित्सा शास्त्रस्य, वास्तुविज्ञानेन सह अर्वाचीन गृह निर्माण कला तत्र अस्ति, नृत्य कला एवं तो योग शास्त्रे दर्शितानि आसनानि तेषां प्रयोगः तथैव किमपि एव करणीयम् अस्ति। अस्तु तर्हि वयं सर्वे कृतकृत्या इदानीम् अस्माकम् उमाकान्त पण्डा महोदय सम्प्रार्थ्यन्ते शान्तिमन्त्रम् उपस्थापयन्तु ततः कार्यक्रमम् अग्रे सारयामः। अद्य कामाक्षी अपि अस्ति। कामाख्यम्मा दिल्लीतः LBS आगामिनि काले कदाचित् भवत्याः अपि सुयोगः आगमिष्यति। अस्तु पण्डा महोदय अग्रे सारयन्तु। श्री गुरुभ्यो नमः। हरि ओम। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति अंतरिक्षं शांति पृथ्वी शांति रापः शांति ओषधय शांतिः वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु सर्वे जयतु भारतम जयतु संस्कृतम जयतु भारतम जयतु व्यासाय नमः।